ॐ ह्रीं नमः कमलवासने स्वाहा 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 स्वाहा। ॐ ह्रीं श्रीं श्री राजाधीश्वरी नमः स्वाहा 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 स्वाहा। ॐ नमो चण्डिकायै स्वाहा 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 स्वाहा। ॐ ह्रीं क्लीं चामुण्डिके स्वाहा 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 स्वाहा। ॐ ह्रीं दुर्गाय नमः स्वाहा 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 स्वाहा। ॐ ह्रीं बलरामगे सर्वभूतानां वाचमुखं पदं स्तम्भय जिह्वां कीलाय बुद्धिविनाशय ॐ स्वाहा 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 स्वाहा। सर्वभैरविनाशाय गुरु स्वाहा। ॐ ह्रीं वराय वरदाय गुरुवटारि नमः स्वाय सर्वगा सिद्धिं गुरु स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं शतोमुखं नरसिंहं भीषणं भद्रं मृत्युमृत्योन्मं स्वाहा। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मृत्युमोक्षमामृता स्वाहा।